ओम श्री गणेशाय नमः। अथ श्री गणपत्यथर्वशीर्षम्। हरिः ओम। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खलविदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तातम् अवपुरस्तातम् अवोत्तरात्तातम् अवदक्षिणात्तातम् अवचोर्ध्वात्तातम् अवाधरात्तातम् सर्वतो मां पाहि पाहि समन्तातम्। त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वमवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौमनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम्। नादः संधानम् संहिता संधिः सैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः। श्रीमहागणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते। स सर्वविघ्नैर्न बाध्यते। स सर्वतः सुखमेधते। स पञ्चमहापापात् प्रमुच्यते। सायमधीयानो दिवस्कृतं पापमनाशयति। प्रातरधीयानो रात्रिकृतं पापमनाशयति। सायं प्रातः प्रयुञ्जानः अपापो भवति। धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयम्। यो यदि मोहादास्यति स पापीयान् भवति। सहस्रावर्तनाद्यं यमकामां धीते तम तवनेन साधयेत्। अनेन गणपतिमभिषिञ्चति स वाग्मी भवति। चतुर्थ्या मनसहस्रं जपति स विद्यावान् भवति।
इत्यदथर्वणवाक्यं ब्रह्माद्याचरणं विद्यान्न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति, यो लाजैर्यजति स यशोवान् भवति, स मेधावान् भवति, यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति, यः साज्यसमुद्दिर्जयति स सर्वं लभते, स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवति, सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धिमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महाप्रत्यवायात् प्रमुच्यते, स सर्वविद् भवति, स सर्वविद् भवति य एवं वेद इत्युपनिषत्। श्रीगणपति स्तोत्र। जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद्बलिं बघ्नताम्, स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धराम्। पार्वत्या महिषासुरप्रमथने सिद्धादिपैः सिद्धये, ध्यातः पञ्चशरेण विश्वजितये पायात् सनागाननः। विघ्नध्वान्तनिवारणेकतरणी विघ्नाटवी हव्यवाड्, विघ्नव्यालकुलाभिमानगरुडो विघ्ने भवा पञ्चाननः। विघ्नो तुङ्गगिरिप्रभेदनपविर् विघ्नाम्बुधेर्वाडवो, विघ्नाघोघघनप्रचण्डपवनो विघ्नेश्वरः पातु नः। खरवं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं, पश्यन्दनमदगन्धलुब्धमधुव व्यालोलगण्डस्थलं। दन्ताघातविदारितारिरुधिरे सिन्दूरशोभाकरं, वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं। गजाननाय महसे प्रत्योहतिमिरच्छिदे, अपारकरुणापूरतरङ्गे तदृशे नमः। अगजानन पद्मार्कं गजाननमहर्निशम्, अनेकदन्तं भक्तानामेकदन्तमुपास्महे। श्वेताङ्गं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः, क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं। दोर्भिः पाशाङ्कुशाब्जा भवरमनसं चन्द्रमौलिं त्रिनेत्रं, त्यागेच्छान्त्यर्थमेषं गणपतिममलं श्रीसमेतं प्रसन्नम्। आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं, विघ्नान्तकमविघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्धया। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये, विश्वोद्गतेः कारणमीश्वरमुवा तस्मै नमो विघ्नविनाशनाय। विघ्नेशवीर्याणि विचित्रकाणि वन्दे जनैर्माद्गधे स्मृतानि। श्रुत्वा समुत्तिष्ठ गजाननत्वं, ब्राह्मे जगन्मङ्गलकं कुरुष्व। गणेश हेरम्ब गजाननेति महोदरस्वानुभवप्रकाशिन्, वरिष्ठसिद्धि प्रियबुद्धिनाथ वदन्त एवं त्यजत प्रभीतिः। अनेकविघ्नान्तकवक्रतुण्ड श्वशङ्ग्यवासिंश्च चतुर्भुजेति, कवीशदेवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीतिः। अनन्तचिद्रूपमयं गणेशं यवेदभेदादिविहीनमाद्यं, हृदि प्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं, सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः। यदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं, नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः। सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति, अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः। यमयोगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवेन नौति, अतः प्रणामेन सुसिद्धितोऽस्तु
तमेकदन्तं शरणं व्रजामः। देवेन्द्रमौलिमन्दार मकरन्दकणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः। एकदन्तं महाकायं लम्बोदर गजाननं विघ्ननाशकरं देवं हेरम्ब प्रणमाम्यहम्। यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। हरिः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तातम् अवपुरस्तातम् अवोत्तरात्तातम् अवदक्षिणात्तातम् अवचोर्ध्वात्तातम् अवाधरात्तातम् सर्वतो मां पाहि पाहि समन्तातम् त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वमगुणत्रयातीतः त्वमवस्थात्रयातीतः त्वमदेहत्रयातीतः त्वमकालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः संधानं संहिता संधिः सैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवस्कृतं पापमनाशयति प्रातरधीयानो रात्रिकृतं पापमनाशयति सायं प्रातः प्रयुञ्जानः अपापो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहादास्यति स पापीयान् भवति
सहस्रावर्तनाद्यं यमकामां धीते तमतवनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनसंस्रं जपति स विद्यावान् भवति इत्यदथर्वणवाक्यं ब्रह्माद्याचरणं विद्यान्न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमुद्दिर्जयति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यगृहे महानद्यां प्रतिमासन्निधौ वाजप्त्वा सिद्धिमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति य एवं वेद इत्युपनिषत् श्रीगणपति स्तोत्र जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद्बलिं बघ्नताम् स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धराम् पार्वत्या महिषासुरप्रमथने सिद्धादिपैः सिद्धये ध्यातः पञ्चशरेण विश्वजितये पायात् सनागाननः विघ्नध्वान्तनिवारणे कतरणी विघ्नाटवी हव्यवाड् विघ्नव्यालकुलाभिमानगरुडो विघ्ने भवा पञ्चाननः विघ्नो तुंगगिरिप्रभेदन पविर विघ्नाम्बुधेर्वाडवो विघ्नाघोघघन प्रचंड पवनो विघ्नेश्वरः पातु नः खरवं स्थूलतरुं गजेन्द्रवदनं लंबोदरं सुन्दरं प्रश्यन्दनमदगन्धलुब्धमधुव व्यालोलगण्डस्थलं दन्ताघातविदारितारिरुधिरेः सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूरतरङ्गे तदृशे नमः अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुवर्णरतिलकं रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशाब्जा भवरमनसं चन्द्रमौलिं त्रिनेत्रम् त्यागेच्छान्त्यर्थमेषं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकमविघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्धया यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरमुवा तस्मै नमो विघ्नविनाशनाय विघ्नेशवीर्याणि विचित्रकाणि वन्दे जनैर्माद्गधे स्मृतानि श्रुत्वा समुत्तिष्ठ गजाननत्वं ब्राह्मे जगन्मङ्गलकं कुरुष्व गणेशहेरम्ब गजाननेति महोदरस्वानुभवप्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्त एवं त्यजत प्रभीति अनेक विघ्नान्तक वक्रतुंड स्वसंज्ञवासिंश्च चतुर्भुजेति कवीश देवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीति अनंत चिद्रूपमयं गणेशं यवेद भेदादिविहीनमाद्यं हृदिप्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता मायातया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति
अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः। यमयोगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवेन नौति। अतः प्रणामेन सुसिद्धितोऽस्तु तमेकदन्तं शरणं व्रजामः। देवेन्द्रमौलिमन्दार मकरन्द कणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः। एकदन्तं महाकायं लम्बोदर गजाननं विघ्ननाशकरं देवं हेरम्ब प्रणमाम्यहम्। यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। हरिः ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतमुवच्मि सत्यमुवच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वमगुणत्रयातीतः त्वमवस्थात्रयातीतः त्वमदेहत्रयातीतः त्वमकालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः संधानं संहिता संधिः सैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवस्कृतं पापमनाशयति प्रातरधीयानो रात्रिकृतं पापमनाशयति
सायं प्रातः प्रयुञ्जानः अपापो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयम् यो यदि मोहादास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यमकामामधीते तमतवनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनसंस्रं जपति स विद्यावान् भवति इत्यदथर्वणवाक्यं ब्रह्माद्याचरणं विद्यान्न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमुद्दिर्जयति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यगृहे महानद्यां प्रतिमासन्निधौ वाजप्त्वा सिद्धिमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत् श्रीगणपति स्तोत्र जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद्बलिं बघ्नताम् स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धराम् पार्वत्या महिषासुरप्रमथने सिद्धादिपैः सिद्धये ध्यातः पञ्चशरेण विश्वजितये पायात् सनागाननः विघ्नध्वान्तनिवारणे कतरणी विघ्नाटवी हव्यवाड् विघ्नव्यालकुलाभिमानगरुडो विघ्ने भवा पञ्चाननः विघ्नो तुंगगिरिप्रभेदन पविर विघ्नाम्बुधेर्वाडवो विघ्नाघोघघन प्रचण्ड पवनो विघ्नेश्वरः पातु नः खरवं स्थूलतरुं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रश्यन्दनमदगन्धलुब्धमधुव व्यालोलगण्डस्थलं दन्ताघातविदारितारिरुधिरेः सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूरतरङ्गे तदृशे नमः अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे श्वेताङ्गं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुवर्णरतिलकं रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशाब्जा भवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्त्यर्थमेषं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकमविघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्धया यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरमुवा तस्मै नमो विघ्नविनाशनाय विघ्नेशवीर्याणि विचित्रकाणि वन्दे जनैरमाद्गधे स्मृतानि श्रुत्वा समुत्तिष्ठ गजाननत्वं ब्राह्मे जगन्मङ्गलकं कुरुष्व गणेश हेरम्ब गजाननेति महोदरस्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्त एवं त्यजत प्रभीतिः अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासिंश्च चतुर्भुजेति कवीश देवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीतिः अनंत चिद्रूपमयं गणेशं यवेद भेदादिविहीनमाद्यं हृदिप्रकाशस्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं
तमेकदन्तं शरणं व्रजामः। यदीयवीर्येण समर्थभूता मायातया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः। सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः। यमयोगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवेन नौति अतः प्रणामेन सुसिद्धितोऽस्तु तमेकदन्तं शरणं व्रजामः। देवेन्द्रमौलिमन्दार मकरन्द कणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः। एकदन्तं महाकायं लम्बोदर गजाननं विघ्ननाशकरं देवं हेरम्ब प्रणमाम्यहम्। यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर।